எப்படி இந்த காலேஜ் யூனிவர்சிட்டியில் செமினார்கள்லாம் நடத்துகிறாளோ அது மாதிரி நிறைய சபைகள்லாம் நடத்தி நிறைய ரிசர்ச் எல்லாம் பண்ணி வேதங்கள் நமக்காக வந்திருக்கு. வேதாகா சர்வஹிதார்த்தாய, அந்த வேதங்களை சரியான முறையில் பாதுகாத்து வித்யை ரட்சிப்போம், வித்வான்களை போஷிப்போங்கிற நல்ல உத்தேசத்தோடு இந்த காரியக்கிரமங்கள் மேன்மேலும் வருஷா வருஷம் ஒவ்வொரு ப்ரோக்ராம் இது மாதிரி செலக்ட் பண்ணி எடுத்துட்டு இந்த ரிக்வேத பிரச்சாரம், வேத பிரச்சாரம்காக எல்லாரும் சேர்ந்து வேலை பண்ணி எந்த ஒரு உத்தேசத்துக்காக பெரியவா அந்த காலத்தில் 17 ரூபாயிலேருந்து ஆரம்பித்து நட்சத்திர காணிக்கைன்னு ஆரம்பித்து அவளுக்கெல்லாம் பிரசாதங்கள்லாம் அமிச்சு அப்படி ஒரு சமுதாய இயக்கமாக இதை பண்ண. அதனால எல்லாரும் ஈடுபட்டுக்கணும், அதில் எல்லாரும் ஈடுபட்டுக்கணுங்கிறது தான் ஆஸ்திகா. எல்லாருமே இந்த வேத வித்தியை வளர்க்கறதுல, சாஸ்திர வித்தியை வளர்க்கறதுல ஈடுபடணும். ஹர ஹர நம பார்வதி பதயே, ஹர ஹர மகாதேவ். अथ प्रथमाष्टके द्वितीयोऽध्यायः। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। अयं देवाय जन्माने स्तोमाः, स्तोमो विप्रेभिरासया, आसयेत्या आसया। अकारिरत्नधातमः, रत्नधाता मयते रत्नधातमः। इन्द्राय वचो युजा ततक्षुः, वचो युजेति वचः युजा ततक्षुर्मनसा, मनसा हरि इति हरि। शमेभिर्यज्ञम्, आशतेत्या आशत। रक्षन्नासत्याभ्याम् परिज्मानम् सुखम्, परिज्मानमिति परिज्मानम् सुखम् रथम्, सुखमिति सुखम् रथमिति रथम्। रक्षन् धेनुम् सपर्दुघामिति सपहार्दुघाम्। युवाना पितरा पुनः सत्यमन्त्राः, पुनरिति पुनः सत्यमन्त्रा ऋजूयवाः, सत्यमन्त्रा इति सत्यमन्त्राः। ऋजुयवजत्रुजुयवाः। ऋभवो विष्ट्यक्रत, अक्रदेत्यक्रत। संवाह वो मदा आसः, मदा आसो अग्मत, अग्मतेन्द्रेण इन्द्रेण च मरुत्वात, मरुत्वतेति मरुत्वात। आदित्येभिश्च च राजाभिरिति राजाभिः। उतत्यं चमसन्नवम्, नवम् त्वष्टुः, त्वष्टुर्देवस्य निष्कृतमिति निःकृतम्। अकर्त चतुरः पुनरिति पुनः। तेनाः नो रत्नानि धत्तन त्रिरासाप्तानि, आसाप्तानि साप्तानि सुन्वत इति सुन्वते। एकमेकम् सुषस्तिभिः, एकमेकमित्येकम् सुरस्तिभिरिति सुरस्तिभिः। अधा आहरजन्त वह्नयो भाजन्त, अभाजन्त सुकृत्यजेति सुकृत्यजा। भागम् देवेषु यज्ञिजमिति यज्ञिजम्। इहेन्द्राग्नि इन्द्राग्नि इति इन्द्राग्नि। उपह्वजे तयोरित् इत्सोमम्, स्तोमहमुष्मसि उष्मसीत्युष्मसि। ता सोमम् सोमपातहमा, सोमपातमेति सोमपातहमा। ता
यज्ञेषु प्रशंसत शंसतेन्द्राग्ने इन्द्राग्ने शुम्भत इन्द्राग्ने इति इन्द्राग्ने शुम्भता नरः नर इति नरः ता गायत्रेषु गायत्रेषु गायत गायते ते गायत ता मित्रस्य प्रशस्तये प्रशस्तय इन्द्राग्ने प्रशस्तयजते प्रशस्तये इन्द्राग्ने ता इन्द्राग्ने इति इन्द्राग्ने ता हवामहे हवामह इति हवामहे सोमपा सोमः पीतये सोमपेति सोमापा सोमापीतये इति सोमपीतये उग्रा सन्ता हवामहे हवामह उपेदम् इदम् सवानम् सुतमिति सुतम् इन्द्राग्ने येह इन्द्राग्ने इति इन्द्राग्ने येह इह गच्छतामिति गच्छताम् ता महान्ता सरस्वती इन्द्राग्ने सरस्वती इति सरस्वती इन्द्राग्ने रक्षाः इन्द्राग्ने इति इन्द्राग्ने रक्षा उब्जतमित्युब्जतम् अप्राजाः सन्तु सन्वत्रिणाः अत्रिणजित्यत्रिणाः तेन सत्येन जागृतमधिप्रचेतुने पदे प्रचेतुनजिति प्रचेतुने पद इति पदे इन्द्राग्ने शर्म इन्द्राग्ने इति इन्द्राग्ने शर्म यच्छतमिति यच्छतम् प्रातर्युजेति प्रातः युजा बोधजाश्विनौ आश्विनावेह येह इह गच्छतामिति गच्छताम् अस्य सोमस्य पीतये इति पीतये या सुरथा रथीतः वा सुरथेति सुरथा रथीता मोभा रथितमेति रथितः वा उभा देवादिविस्पृशा दिविस्पृशेति दिविस्पृशा अश्विनाता ता हवामह इति हवामहे या वां कषा मधुमत्यश्विना मधुमतेति मधुमते अश्विना सोनृता आवतीति सोनृता आवते तया यज्ञम् मिमिक्षतमिति मिमिक्षतम् न हि वामस्ति दूरके यत्र रथेन गच्छाथ इति गच्छाथः अश्विना सोमिनो गृहमिति गृहम् हिरण्यपाणिमूतये हिरण्यपाणिमिति हिरण्यपाणिम् ऊतये सवितारमुपह्वये ह्वय इति ह्वये सचेत्ता देवता पदमिति पदम् नपातमवासे सवितारमुपस्वहे स्वहेति स्वहे तस्य व्रतान्युष्मसेत्युष्मसे भक्तारम् हवामहे भक्तारमिति भक्तारम् हवामहे वसोश्चित्रस्य राधास इति राधासः सवितारम् दृक्षासमिति दृक्षासम् सखा आनि निषीदत सीदत सविता स्तोम्यो नुनाः नयति नः दाता राधांसि शुम्भतेति शुम्भते अग्ने पत्नीरिह आवाह वह देवानामुषतीः उपेत्युप तुष्टारम् सोमः पीतये इति सोमः पीतये आग्नाः ना अग्न इहावासे होत्राम्
होत्राम् यविष्ठभारातीम् भारातीमिति भारातीम् वरोत्रीम् धिषणाम् वह वहेति वह अभिनाः नो देवीः देवीरवासा अवासा महः शर्माना नृपत्नीरिति नृपत्नीः अच्छिन्नपत्राः सरन्ताम् अच्छिन्नपत्रा इत्यच्छिन्नपत्राः सरन्तामिति सरन्ताम् इन्द्राणीमुपह्वजे वरुणानीम् स्वस्तरे इति स्वस्तरे अग्नायीम् सोमः पीतजे इति सोमः पीतजे महीद्योः पृथिवी च नः न इमम् यज्ञम् मिमिक्षतामिति मिमिक्षताम् विवृतान्नाः नो भरीमभिरिति भरीमभिः तयोरित् यद्घृतवत्पजाः घृतवदिति घृतवत् पयो विप्रारिहन्ति धीतिभिरिति धीतिभिः गन्धर्वस्य ध्रुवे पदे इति पदे स्योना पृथिवी भवानक्षरा निवेशनीति निवेशनि यच्छानः नः शर्मा सप्रथ इति सप्रथाः अतो देवाः अवन्तु नः नो यताः यतो विष्णुर्विचक्रमे विचक्रमयते विचक्रमे पृथिव्याः सप्तधामाभिरिति धामभिः इदम् विष्णुर्विचक्रमे चक्रमे त्रेधानि निदाधे दधे पदमिति पदम् समोऽहमिति साम् ऊढम् अस्य पांसुर इति पांसुरे त्रीणि पदावि विचक्रमे चक्रमे विष्णुर्गोपाः गोपा अदाभ्यः इत्यदाभ्यः अतो धर्माणि धारयन्निति धारयन् विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे इति पस्पशे इन्द्रस्य युज्यः सखेति सखाः तद्विष्णोः परमम् पदम् सदा पश्यन्ति सूरज इति सूरजाः दिवि चक्षुः दिवेति दिवे इव चक्षुरातहतमित्यातहतम् तद्विप्रासो विपञ्जवो जागृवांसाः जागृवांसयते जागृवांसाः समिन्धते इन्धत इति इन्धते यत्परमम् पदमिति पदम् तीव्राः सोमास आगाहि गह्याशीर्वन्तः सुताः आशीर्वन्त इत्याशीर्वन्तः सुता इम इमे पायो इति वायो तान् प्रस्थितान् प्रस्थितानिति प्रस्थितान् पिबेति पिब उभा देवादिविस्पृशा दिविस्पृशेन्द्रवायो दिविस्पृशेति दिविस्पृशा इन्द्रवायो हवामहे इन्द्रवायो इति इन्द्रवायो हवामः इति हवामहे अस्य सोमस्य पीतये इन्द्रवायो मानोजुवा इन्द्रवायो इति इन्द्रवायो मनोजुवा विप्राः मनोजुवेति मनः जुवा विप्राः हवन्त ऊतये ऊतयेत्योतये सहस्राक्षाधिजः सहस्राक्षेति सहस्र अक्षा धिजस्पति
पति इति पते मित्रम् वयम् हवामहे वरुणम् सोमः पीतजे इति सोमः पीतजे जज्ञाना पूतदक्षसेति पूतदक्षसा ऋतेन यौ यावृता वृथौ ऋतावृथा आवृतस्य ऋतवृथा विद्युता वृथौ ऋतस्य ज्योतिषस्पति पति इति पति ता मित्रावरुणा हुवे इति हुवे वरुणः प्राविता भूवत् प्रावितेति प्राविता भुवन्मित्रः मित्रो विश्वाभिरूतिभिः ऊतिभिरित्योतिभिः करहतान्नः नः सुराधासजिति सुराधासः मरुत्वन्तम् हवामः इन्द्रवा सोमः पीतजे सोमः पीतज इति सोमः पीतजे सजोरिति साजोः गणेनः तृम्पत्वितिः तृम्पतो इन्द्रज्येष्ठा मरुद्गणाः इन्द्रज्येष्ठा इति इन्द्रज्येष्ठाः मरुद्गणा देवासः मरुद्गणा इति मरुद्गणाः देवासः पूषा रातज इति पूषा रातजः विश्वे मम श्रुता हवमिति हवम् हतवृत्रम् सुदानव इन्द्रेण सुदानव इति सुदानवः इन्द्रेण सहसा युजेति युजा मानाः नो दुःशंसा ईशता दुःशंसयते दुःशंसाः ईशतेति ईशता विश्वान् देवान् हवामहे मरुतः सोमः पीतजे इति सोमः पीतजे उग्राहि वृष्णिः मातरः इति वृष्णिः मातरः जजहतामिव तञ्जतुः जजहतामिवेति जजहताम् इव तञ्जतुर्मरुता अहमेति येति धृष्णुजेति धृष्णुया यच्छुभम् याथना नर इति नरः हस्कारात् विद्युतस्परे विद्युतजते विद्युताः पर्यताः अतो जाता अवन्तु नः नजति नः मरुतो मृळयन्तु नः नजति नः पूषन् चित्रपर्हिषमाघृह्णे चित्रपर्हिषमिति चित्रपर्हिषम् आघृह्णे धरुणम् दिवजते दिवः अजानष्टम् यथा पशुमिति पशुम् पूषा आघृणिरपागोलम् गुहा अपागोलमित्यपगोलम् गुहा हितमिति हितम् अविन्दच्चित्रपर्हिषम् चित्रपर्हिषमिति चित्रपर्हिषम् उतो इत्युतो मह्यमिन्दोभिः इन्दोभिरितेन्दोभिः षड्युक्तानुशेषीधत् गोभिर्यवम् न चर्कृषदिति चर्कृषत् अम्बयो यन्त्यध्वाभिः अध्वाभिर्जामजाः अध्वाभिरित्यध्वभिः जामजो अध्वर्यतामित्यध्वर्यताम् पृञ्चतेर्मधूना पज इति पजाः अमूर्याः या उपसूर्ये याभिर्वा सूर्याः सूर्यः सहेति सह तानाः नो हिन्वन्त्वध्वरमित्यध्वरम् अपो देवीरुपह्वजे वजे यत्र गावः पिबन्ति नः न इति नः सिन्धुभ्यः सिन्धुभ्य इति सिन्धुभ्यः कर्तुम् हविरिति हविः अप्स्वा अन्तः अप्स्वित्यपत्सो
अन्तरमृतम् अमृतामप्सु अप्सु भेषजम् अप्स्वित्यप्सु भेषजमपा अपामुत उत प्रशस्तये प्रशस्तय इति प्रशस्तये देवा भवात भवात वाजिनाः वाजिन इति वाजिनाः अप्सु मे अप्स्वित्यप्सु मे सोमाः सोमो अब्रवीत् अब्रवीदन्तः अन्तर्विश्वानि विश्वानि भेषज भेषजेति भेषज अग्निम् च विश्वशम्भुवम् विश्वशम्भुवमापाः विश्वशम्भुवमिति विश्वशम्भुवम् आपश्च च विश्वभेषतीः विश्वभेषतीरिति विश्वभेषतीः आपः प्रणीता प्रणीतभेषजम् भेषजम् वरोथम् वरोथम् तन्वे तन्वे मम ममेति मम ज्योक्च च सूर्यम् सूर्यम् दृशे दृश इति दृशे इदमा आपः आपः प्रवाहत वहत यत् यत्किम् किञ्च च दुरितम् दुरितम् मयि दुरितमिति दुहितम् मयीति मयि यद्वा वाहम् अहमाभिदुद्रोह अभिदुद्रोह यत् अभिदुद्रोहेत्याभिदुद्रोह यद्वा वाशेपे शेप उत उतानृहृतम् अनृहृतमित्यनृहृतम् आपो अद्य अद्यानो अन्वहचारिषम् अचारिषम् रसेन रसेन समहगस्महि अगस्महीत्यहगस्महि पयस्वानग्ने अग्न आगाहि आगाहि गहितम् तम् मासम् संसृज सृजवर्चसा वर्चसेति वर्चसा सम्मा माग्ने अग्ने वर्चसा वर्चसा सृज सृजसम् सम्प्रजया प्रजयासम् प्रजयेति प्राजया समायुष आयुषेत्यायुष विद्युर्मे मे अस्य अस्य देवाः देवा इन्द्राः इन्द्रो विद्यात् विद्यात् सह सह ऋषिभिः ऋषिभिरित्यषिभिः कस्य नूनम् नूनम् कातमस्य कतमस्यामृतानाम् अमृतानाम् मनामहे मनामहे चारो चारो देवस्य देवस्य नाम नामेति नाम को नाह नो मह्यै मह्या अधिहितये अधिहितये पुनः पुनर्दात् दात्पितरम् पितरम् च दृशेयम् दृशेयम् मातरम् मातरम् च चेतिः च अग्नेर्भजम् भजम् प्रथमस्य प्रथमस्यामृतानाम् अमृतानाम् मनामहे मनामहे चारो चारो देवस्य देवस्य नाम नामेति नाम स नाह नो मह्यै मह्या अधिहितये अधिहितये पुनः पुनर्दात् दात्पितरम् पितरम् च दृशेयम् दृशेयम् मातरम् मातरम् च चेतिः च अभित्वा त्वादेव देवसवितः सवितरीशानम् ईशानम् वार्याणाम् वार्याणामिति वार्याणाम् सरावन् अवन्भागम् भागमीमहे ईमः इति ईमहे यश्चित् चिद्धे हिते स इत्था इत्था भगाः भगः शशमानः शशमानः पुरा पुरा निदः निद इति निदः अद्वेषो हस्तायोः हस्तायोर्दधे दध इति दधे भगः भक्तस्य ते भगः भक्तस्येति भग भक्तस्य ते वयम् वयमुत उदाशेम अशेम तव तवापहसा अपसेत्यपहसा मूर्धानम् राजः राज आरभे आरभयत्यारभे न हि ते क्षत्रम् क्षत्रम् न सहाः सहो न मन्युम् मन्युम् वजाः वयश्च न नामी अमी पतयन्तः अमी इत्यमी
पतयन्त आपुः आपुरित्यापुः नेमाः इमा आपाः आपो अनिमिषम् अनिमिषम् चरन्तीः अनिमिषमित्यानिमिषम् चरन्तेर्न न ये वातस्य प्रविनन्ति प्रविनन्त्यभ्वम् प्रविनन्तेति प्रविनन्ति अभ्वमित्यभ्वम् अबुध्ने राजा वरुणो वनस्योर्ध्वम् ऊर्ध्वम् स्तूपम् ददते पूतदक्ष इति पूतदक्षः नीचीनास्थुः स्थुरुपरि बुध्न येषामस्मे अन्तः अस्मेरित्यस्मे अन्तर्निहिताः केतवाः निहिता इति निहिताः केतवः स्युरिति स्युः पूर्वम् हि राजा वरुणश्चकार सूर्याय अन्वेतवा इत्यनु एतवै ॐगित्यो अपदे पादा प्रतिधातवे कः प्रतिधातव इति प्रतिधातवे अकरुत उतापवक्ता अपवक्ता हृदयाभिधाः अपवक्तेत्यापवक्ता हृदयाभिधश्चित् हृदयविध इति हृदयाभिधाः चिदिति चित् शतन्ते ते राजन्भिषदाः भिषदः सहस्रमुर्वी कभीरा सुमतिः सुमतिरिति सुमतिः ते अस्त्वित्यस्तु बाधस्व दूरे निरृहतिम् पराचैः निरृहतिमिति निरृहतिम् पराचैः कृतम् चिदेनाः येनः मुग्ध्यस्मदित्यस्मत् अमीयित्यमी यदृक्षाः वृक्षा निहितास निहितास इति निहितासः उच्चानक्तम् तदश्रे कुहाचित् दिवे एयुः ईयुरिति ईयुः अरब्धानि वरुणस्य व्रतानि विचाकाशच्चन्द्रमाः विचाकाशदिति विचाकाशत् चन्द्रमा नक्तहमेति येतीत्येति तत्त्वा यामि ब्रह्माणा वन्दहमानस्तत् तदाशास्ते शास्ते यजमानो हविर्भिरिति हविः अहेलमानो वरुणेह इह बोधिरुशंसेत्युरुशंस मानाः न आयुः प्रमोषीः मूषीरिति मोषीः तादित् इन्नक्तम् तद्दिवा मह्यमाहुः आहुस्तदयम् अयम् केतो हृद आवि विचष्टे चष्ट इति चष्टे सुनश्ये भोजम् यमह्वद्ग्रभीतः सः सो अस्मान् राजा वरुणो मुमोक्तुमिति मुमोक्तु सुनश्ये बोहि गृभीतस्त्रिषु त्रिष्वा आदित्यम् द्रुपदेषु बद्धः द्रुपदेष्विति द्रुपदेषु बद्ध इति बद्धः एनम् राजा वरुणः सुसृज्यात् विद्वान् अदब्धोऽपि मुमोक्तु पाशादिति पाशान् अवहते ते हेळो वरुण नमोभिरव
नमो अभिरिति नमः अपायज्ञेभिः यज्ञेभिरीमहे ईमहे हविर्भिः हविर्भिरिति हविः क्षयन्नस्मभ्यम् अस्मभ्यामसुर असुरप्रचेतः प्रचेता राजन् प्रचेतयति प्रचेतः राजन्नेनांसि येनांसि शिश्रथः शिश्रथः कृतानि कृतानीति कृतानि उदुत्तमम् उत्तमम् वरुण उत्तममित्युत्तमम् वरुणपाशम् पाशमस्मत् अस्मदव अव अधमम् अधमम् विमध्यमम् मध्यमम् श्राथाय श्रथयेति श्रथया अथा वयम् वदमादित्य आदित्यव्रते व्रते तव तवानागतः अनागसो अरिहितये अरिहितये स्याम स्यामेति स्याम यच्चीते चेद्धे हिते ते विशाः विशो यथा यथा प्रदेव देववरुण वरुणव्रतम् व्रतमिति व्रतम् हिनेमसिद्यविद्यवे द्यविद्यवे मानाः नो बधाय बधाय हत्नवे हत्नवे दिहीडानस्य दिहीडानस्य हरीरथः रीरथ इति रीरथः माह्रेणानस्य हृणानस्य मन्यवे मन्यव इति मन्यवे विव्रणीकाय वृणीकाय हते ते मनाः मनो रथीः रथीरश्वम् अश्वन्न न सन्दिहितम् सन्दिहितमिति सान्दिहितम् गेद्भिर्वरुण गेद्भिरिति गेहिभिः वरुण सीमहि सीमहीति सीमहि पराहि हिमे मे विमन्यवः विमन्यवः पतन्ति विमन्यव इति विमन्यवः पतन्ति वस्या इष्टये वस्या इष्टय इति वस्याः इष्टये वयो न वसतीः वसतीरुप उपेत्युप कदा क्षत्रश्रियम् क्षत्रश्रियन्नरम् क्षत्रश्रियमिति क्षत्राश्रियम् नरमावरुहणम् आवरुहणम् वरुहणम् करामहे करामः इति करामहे मृळीकायोः रुचक्षासम् उरुचक्षासमित्योरुचक्षासम् तालित् यत्समानम् समानमाशाते आशाते वेनन्ता आशाते इत्याशाते वेनन्ता न प्रयुच्छतः युच्छत इति युच्छतः धृतव्राताय दाशुषे धृतव्रातायेति धृता प्रहताय दाशुष इति दाशुषे वेदायः यो वीणाम् वीणाम् पदम् पदमन्तरिक्षेण अन्तरिक्षेण पतहताम् पततामिति पतताम् वेदा नावः नावः समुद्रजाः समुद्रज इति समुद्रजाः वेदा मासः मासो धृतव्रातः धृतव्रातो द्वादश धृतव्रात इति धृता व्रातः द्वादश प्रजापहतः प्रजापहत इति प्रजापहतः वेदायः य उपजायहते उपजायात इत्युपजायहते वेदवातस्य वातस्य वर्तरिम् वर्तरिमुरोः पुरोर्विश्वस्य ऋश्वस्य बृहतः बृहत इति बृहतः वेदाये ये अध्यासहते अध्यासात इत्याधि आसहते निशासात ससात धृतव्रातः धृतव्रातो वरुणः धृतव्रात इति धृता व्रातः वरुणः पस्त्या आसो पस्त्या आस्व येत्या साम्राज्याय सुक्रतोः साम्राज्यायेति साम्राज्याय सुक्रतुरिति सुक्रतोः अतो विश्वानि विश्वान्यद्भूता अद्भूता चिकित्वान् अभिपश्यति पश्यतीति पश्यति कृतानि या च कर्त्वा कर्त्वेति कर्त्वा सनाः नो विश्वाः विश्वाः सुक्रतोः सुक्रतुरादित्यः सुक्रतुरिति सुक्रतोः आदित्यः सुपथा सुपथा करत् सुपथेति सुपथा करतिति करत् प्रणाः न आयूंषि
आयोंषितारिषत् तारिषतिः तारिषत् बिभ्रद्रापिम् द्रापिम् हिरण्यजम् हिरण्यजम् परुनः परुनो वस्त वस्तनिर्निजम् निर्निजमिति निहिनिजम् परिस्पशाः स्पशोनि निषेदिरे सेदिर इति सेदिरे नयम् यम् दिप्सन्ति दिप्सन्ति दिप्सवाः दिप्सवो न द्रुह्वानः द्रुह्वानो जनानाम् जनानामिति जनानाम् न देवम् देवमभिमातयः अभिमातयित्यभिमातयः भूतयः यो मानुषेषु मानुषेष्वायशाः आयशाः यशश्चक्रे चक्रे असामि असाम्या येत्या अस्माकमुदरेषु उदरेष्वा येत्या पराः मे यन्ति यन्ति धीरजाः धीरजो गावाः गावो न गव्योतीः गव्योतीरनो अन्विद्यनो इच्छन्ति रुचक्षासम् उरुचक्षासमित्योरुचक्षासम् सन्नो नुवोचावहि वोचावहि पुनः पुनर्यताः यतो मे मधु मध्वाभृतम् आभृतमित्याभृतम् होते एव क्षतहसे होते वेति होता इव क्षतहसे प्रियम् प्रियमिति प्रियम् दर्शन्नो न विश्वदर्शतम् विश्वदर्शतम् दर्शम् विश्वदर्शतमिति विश्वदर्शतम् दर्शम् रथम् रथमधि अधिक्षमि क्षमेति क्षमि एताजुषत जुषत मे गिराः गिर इति गिराः इमम् मे वरुण श्रुधि श्रुधि हवम् हवमद्य अद्या च मृळय मृळयेति मृळय त्वामावस्युः अवस्युराचहके आचहके चक इति चके त्वम् विश्वस्य मेधिरदिवः दिवश्च जग्मः ग्मश्च च राजसि राजसीति राजसि स यामहनि प्रतिश्रुधि श्रुधीति श्रुधि उदुत्तमम् उत्तमम् मुहुमुग्धि उत्तममित्युत्तमम् मुग्धिनः नो विपाशम् पाशम् मध्यमम् मध्यमम् श्रुतेति धृत अधवानि जीवसे जीवस इति जीवसे वसिष्वाहि वियेध्य वस्त्राण्योर्जाम् ऊर्जाम् पत इति पते सेमन्नो अध्वरम् यज निनाः नो होता वरेण्यः वरेण्यः सदा यविष्ठमन्माभिः अग्ने दिविद्माता वचाः वच इति वचाः आहि हिष्म स्मा सूनवे पिताभिः आपिर्यदहति यदत्यापजे आपजयत्यापजे सखा सख्ये वरेण्यः वरेण्य इति वरेण्यः आनाः नो बर्हिः रिषादासो बरुनो मित्रः मित्रो अर्यमा अर्यमेत्यर्यमा सीदन्तु मनुषो यथेति यथा पूर्व्या होतरस्य अस्य नाः नो मन्दस्व सख्यस्य च चेतिः च इमा उषो ॐगित्यो शुश्रोधि श्रुधि गिराः गिर इति गिराः यच्चिध्यशश्वतातना देवम् देवम् यदामहे देवम् देवमिति देवम् देवम् यदामहयति यदामहे त्वे इति त्वे यद्धो हूयते हविरिति हविः प्रियो नाः नो अस्तु विष्पतिर्होता मन्द्रो वरेण्यः इति वरेण्यः प्रिया स्वग्नजो भजम् स्वग्नज इति सो अग्नजाः भजमिति भजम्
स्वग्नजो हि स्वग्नज इति सु अग्नजाः हि वार्यम् वार्यम् देवासाः देवासो दधिरे दधिरे च नः न इति नः स्वग्नजो मनामहे स्वग्नज इति सु अग्नजाः मनामः इति मनामहे अथा नः न उभयेषामृत अमृतमर्त्यानाम् मर्त्यानामिति मर्त्यानाम् मिथः सन्तु प्रशस्तजः प्रशस्तज इति प्रशस्तजः विश्वेभिरग्ने अग्ने अग्निभिरिवम् अग्निभिरित्यग्निभिः इमं यज्ञमिदम् वचाः वच इति वचाः च नो ओधाः धाः सहसो यहो इति यहो अश्वन्ना न त्वा वारहवन्तम् वारवन्दम् वन्दध्यै वारहवन्तमिति वारवन्तम् वन्दध्या अग्निर्नवोभिरिति नवाभिः सम्राजन्तमध्वराणाम् सम्राजन्तमिति सम्राजन्तम् अध्वराणामित्यध्वराणाम् सघानः नः सोनुः शवहसा पृथुप्रहगामा सुषेपाः पृथुप्रहगामेति पृथुप्रहगामा सुषेवचते सोषेपाः मेध्वान् अस्माकम् बभूजादिति बभूजात् सुनाः नो दूराच्च चासात् आसाच्च च निमर्त्यात् मर्त्यादघायोः अघयोरित्यघयोः पाहि सदमित् यद्विश्वायोः विश्वायुरिति विश्वा आयुः इममूषु ओङ्गित्यो त्वमस्माकम् सरिम् गायत्रम् नव्यांसमिति नव्यांसम् अग्ने देवेषु प्रवोचः वोच इति वोचः आनाः नो भज परमेष्वावादेषु आवादेषु वादेषु मध्यमेष्विति मध्यमेषु शिक्षावस्वाः वस्वो अन्तमस्येत्यन्तमस्य विभक्तासि विभक्तेते विभक्ता असिरित्रभानो चित्रभानो सिन्धोः चित्रभानो इति चित्रभानो सिन्धोरोर्मौ ऊर्वा उपाके उपाका एत्या सद्यो दाशुषे क्षरसे क्षरसे यमग्ने अग्ने पृत्सुमर्त्यम् पृत्स्विते पृत्सु मर्त्यमवाः अवादेषु वादेषु यञ्जुनाः जुना इति जुनाः यन्ता शश्वातीरिषाः इष इतीशाः न किहिरस्य अस्य सहन्त्यपर्येता कजस्य पर्येतेति पर्येता कजस्य चितिः चित् वाजो अस्ति श्रवाय्याः श्रवाययति श्रवाय्याः वाजम् विश्वदर्शनिरर्वद्भिः विश्वदर्शनिरते विश्वदर्शनिः अर्वद्भिरित्यर्वद्भिः अस्तु तरुतेति तरुता विप्रेभिरस्तु अस्तु सनिहिता सनितेति सनिहिता जरा अबोधतत् जरा अबोधेति जरा अबोध तद्विविद्धि विषे यज्ञजाज विषे विषे यज्ञयायेति यज्ञयाय स्तोमम् रुद्राय दृशेकमिति दृशेकम् सनाः नो महान् अनिमानो धूमकेतुः अनिमानयत्यनिमानः धूमकेतुः पुरुश्चन्द्रः धूमकेतुरिति धूमकेतुः पुरुचन्द्रगते पुरुचन्द्रः धिरे वाजाय हिन्वतो
हिन्वत्विते हिन्वतो स रेवाङ् एव विष्पतिः रेवानिवेति रेवान् एव विष्पतिर्दैव्याः दैव्यः केतुः शृणोतु नः न गतिः नः उक्थैरग्निः अग्निर्बृहद्भानुः बृहद्भानुरिति बृहद्भानुः नमो महद्भ्यो नमः महद्भ्यजते महद्भ्यः नमो अर्भकेभ्यो नमः नमो युवभ्यो नमः युवभ्यजते युवभ्यः नमः आशिनेभ्यः यदा देवान् यदि शक्नवा मम मा ज्यायासः श्रंसमावृक्षि वृक्षिदेवाः देवा इति देवाः यत्र ग्रावा पृथुबध्न ऊर्ध्वः पृथुबध्नः ऊर्ध्वो भवति सोताव इति सोतावे उलोखालसुतानामित्युलोखालसुतानाम् अवेत् इद्विन्द्र ओङ्गित्यो इन्द्रजल्गुलः जल्गुल इति जल्गुलः यत्र द्वावीव जघना द्वाविवेदि द्वौ इव जघना अधिशवन्या कृता अधिशवन्येत्याधिशवन्या कृतेति कृता उलोखालसुता नामवेद्विन्द्रजल्गुलः यत्र नार्यः अपच्यवमित्यपच्यवम् उपच्यवम् च उपच्यवमित्युपच्यवम् शिक्षात इति शिक्षाते उलोखालसुता नामवेद्विन्द्रजल्गुलः यत्र मन्थाम् विबद्धते रश्मीन् विबद्धते रश्मीन् यमितवा इवेति यमितवै इव उलोखालसुता नामवेद्विन्द्रजल्गुलः यच्चित् चेद्धे हे त्वम् गृहे गृह उलोखलक गृहे इति गृहे उलोखलक युज्यसे इति युज्यसे इह द्युमत्तहमम् वर द्युमत्ताममिति द्युमत्तहमम् वर जजातामिव दुन्दुभिः जजातामिवेति जजाताम् इव दुन्दुभिरिति दुन्दुभिः स्मते ते वनस्पते वाताः वातोऽपि विवाति वात्यग्रम् अग्रवित् इति दीत् अथो इत्यथो इन्द्राय पातहवे सुनो सोमः उलोखलेत्युलोखल आयजीव आजसातहमा आयजीयजी वाजसात माता वाजसातमेति वाजसातहमा ताहि यो उच्चा विदर्भृतः इति विदर्भृतः हरि इवान्धांसि हरि इवेति हरि इव अन्धांसि बप्सते दिवप्सहत तानाः नो अद्य वनस्पतिरुष्वौ वनस्पति इति वनस्पति ऋष्वा ऋष्वेभिः सोत्रभिरिति सोत्रभिः इन्द्राय मधुमत्सुतम् मधुमदिति मधुमत् सुतमिति सुतम् उच्छिष्टम् शिष्टम् चम्बोर्भर सोमम् पवित्र आसृज सृजेति सृज निधेहि धेहि गोरधि अधित्वचीति त्वचि यच्चिद्धि सत्यसोमपाः सोमपा अनाशस्ता इव सोमपा इति सोमपाः अनाशस्ता इव स्मसि अनाशस्ता इवेत्यनाशस्ताः इव स्मसीति स्मसि आतूरा इन्द्रशंसय गोश्वश्वेषु
अश्वेषु शुभ्रिषु शुभ्रिषु सहस्रेषु तुबीमघ तुबिमघेति तुबिमघ क्षिप्रिन् वाजानाम् पते शतीवः शतीवस्तव शतीव इति शतीवः तव दंसनेति दंसना आतूना इन्द्रशंसजगोष्वश्वेषु शुभ्रिषु सहस्रेषु तुबीमघ निष्वापजा स्वापजा मिथूदृशा सस्ताम् मिथुदृशेति मिथुदृशा सस्तामबध्यमाने इत्यबध्यमाने आतूना इन्द्रशंसजगोष्वश्वेषु शुभ्रिषु सहस्रेषु तुबीमघ ससन्तुत्याः त्या अरातजो बोधन्तु शूररातजाः रातज इति रातजाः आतूना इन्द्रशंसजगोष्वश्वेषु शुभ्रिषु सहस्रेषु तुबीमघ समिन्द्र इन्द्रगर्दभम् ऋणनुबन्तम् पापजा अमुजेत्यामुजा आतूना इन्द्रशंसजगोष्वश्वेषु शुभ्रिषु सहस्रेषु तुबीमघ पताति कुण्डृणाच्या दूरम् वाताः वातोपनाहते वनादधे अधेत्यधे आतूना इन्द्रशंसजगोष्वश्वेषु शुभ्रिषु सहस्रेषु तुबीमघ सर्वम् परिक्रोशम् जाहि परिक्रोशमिति परिक्रोशम् जहि जम्भजा कृकदाश्वा अमिति कृकदाश्वम् आतूना इन्द्रशंसजगोष्वश्वेषु शुभ्रिषु सहस्रेषु तुबीमघ आवाह व इन्द्रम् कृविम् यथा वाजजन्तः शतक्रहतुम् वाजजन्तजते वाजयन्ताः शतक्रातुमिति शतक्रहतुम् मम्हिष्ठम् सिञ्च इन्दुभिरितीन्दुभिः शतम् वाजः यः शुचीनाम् सहस्रम् वा समाशिरामिति आशिराम् इदो निम्नम् ॐगित्यो निम्नम् न रीयते इति रीयते संयत् यन्मदाय शुष्मिना एना हि यस्य अस्योदरे उदर इत्युदरे समुद्रो न व्यचो दधे दध इति दधे अजमुहुते ॐगित्यो ते समहतसि अतसि कपोता इव गर्भधिम् कपोता इवेति कपोताः इव गर्भधिमिति गर्भधिम् तच्चेत् चिन्नः न ओहसे ओहस इत्योहसे स्तोत्रम् राधानाम् पते गिर्वा आहो वीरयस्य हते तजिति हिते विभूतिरस्तु विभूतिर्दिवे भूतिः अस्तु सोनृतेति सोनृता ऊर्ध्वस्तिष्ठा न ऊतयेऽस्मिन् वाजे शतक्रतो इति शतक्रतो अन्येषु प्रभावः इति प्रभावहे योगे तवस्तहरम् योगे इति योगे तवस्तारम् वाजे तवस्तारमिति तवहरम् वाजे हवामहे वाजे वाजयति वाजे हवामह इति हवामहे सखाय इन्द्रामूतये ऊतजयित्योतये गमद्यते यदिश्रवहत् श्रवत्सहस्रणेभिः सहस्रणेभिरूतिभिः ऊतिभिरित्योतिभिः वाचेभिरुपनः नो हवमिति हवम् अनुप्रत्नस्योकासः ओकासो हुवे तुः विप्रतिम् नरम्
तु विप्रतिमिति तु विप्रतिम् नरमिति नरम् यन्ते ते पूर्वम् पिता पिता हुवे हुव इति हुवे तन्त्वा वयम् विश्ववाराशास्महे विश्ववारेति विश्ववार आशास्महे शास्महे पुरुहूतेति पुरुहूत सखे वसो वसो जरुद्रुभ्यः वसो इति वसो जरुद्रभ्यजते जरुद्रभ्यः अस्माकम् क्षिप्रणीनाम् सोमपाः सोमपाव्नाम् सोमपा इति सोमपाः सोमपाव्नामिति सोमपाव्नाम् सखे वज्रिन् सखीनामिति सखीनाम् तथा तदस्तु अस्तु सोमपाः सखे सोमपा इति सोमपाः सखे वज्रिन् तथा कृण्वितिः कृणो यथा आहते त उष्मसि इष्टये इति इष्टये रेवतेर्नः नः सधमाद इन्द्रे सधमादयुति सधमादे इन्द्रे सन्तु तु विवाजाः इति विवाजाः क्षुमन्तो याभिः क्षुमन्तगति क्षोमन्ताः याभिर्मदेम मदेमेति मदेम धत्वा वाने त्वावान्त्मना त्वावानिति त्वावाने त्वनाप्तः आप्तस्तोत्रभ्यः स्तोत्रभ्यो धृष्णो स्तोत्रभ्यजति स्तोत्रभ्यः धृष्णवियानः धृष्णो इति धृष्णो यान इति यानः ऋणो रक्षम् न चक्रियोः ओरिति चक्रियोः आयत् यद्दुवाः दुवः शतक्रतवाकामम् शतक्रतो इति शतक्रतो आकामम् कामम् जरितॄणामिति जरितॄणाम् ऋणो रक्षम् अक्षन्न शतेभिरिति शतेभिः शश्वदिन्द्राः इन्द्रः पोप्रोथद्भिर्जिगाय पोप्रोथद्भिरिति पोप्रोथद्भिः जिगाय नानादद्भिः शाश्वसद्भिः नानादद्भिरिति नानादद्भिः शाश्वसद्भिर्धनानि शाश्वसद्भिरिति शाश्वसद्भिः धनानीति धनानि सनाः नो हिरण्यरथम् दंसनावान् हिरण्यरथमिति हिरण्यरथम् दंसनावान्सः दंसनावानिति दंसनावान् सनाः नः सनिता सनये सः सनाः नोदात् अदादित्यादात् आश्विनौ अश्वावत्येषा अश्वावत्येत्यश्ववत्या इषायातम् यातम् शवीरजेति शवीरजा गोमद्दस्रा गोमदिति गोमहत् दस्रा हिरण्यवदिति हिरण्यवत् समानयोजनो हि समानयोजनगिति समानयोजनः वाम् रथो दस्रो दस्रापमर्त्यः अमर्त्ययत्यमर्त्यः समुद्रे अश्विने जहते ईयात इति जहते न्या अघ्यस्य मूर्धनि चक्रम् रथस्य ये मथुरिति ये मथुः परिद्यामन्यत् अन्यदीयते ईयत इति ईयते कस्ते तवुषः कथप्रिये भुजे कथप्रिय इति कथप्रिये भुजे मत्ताः मर्तो अमर्त्यजित्यः मर्त्ये नक्षसे विभावरीति विभावरी वयम् हि हिते ते अमन्मह्यान्तात् अन्तादापहराकात् अपहराकात् पराकादिति पराकात्
अश्वेन न चित्रे चित्रे अरुषि अरुषेत्यारुषि त्वन्त्येभिः येभिरागाहि आगाहि दहि वाजेभिः वाजेभिर्दुहितः दुहितर्दिवः दिव इति दिवः अस्मे रजिम् अस्मे यज्ञस्मे रजिन्नि निधारय धारयति धारय त्वमग्ने अग्ने प्रथमः प्रथमो अङ्गीराः अङ्गीरा ऋषिः ऋषिर्देवः देवो देवानामभवः अभवः शिवः शिवः सखा सखेति सखा तव व्रते व्रते कवयाः कवयोः विद्मनापासः विद्मनापसो जायन्त विद्मनापासगिति विद्मनापसः अजायन्त मरुताः मरुतो भ्राजादृष्टयः भ्राजादृष्टयति भ्राजादृष्टयः त्वमग्ने प्रथमो अङ्गीरस्तमः कविः अङ्गीरस्तमयत्यङ्गीरः तमः कविर्देवानाम् देवानाम् परिभूषसि भूषसि व्रतम् व्रतमिति व्रतम् विभुर्विश्वस्मै विभुर्ते वेद्भुः विश्वस्मै भुवनाय भुवनाय मेधीरः मेधीरो द्विमाता द्विमाता शयुः विमातेति द्विमाता शयुः कातिधा कतिधा चीत् चिदायवे आयवयत्यायवे त्वमग्ने प्रथमो मातरिश्वान आविः आविर्भाव भव सुक्रतूया सुक्रतूया विवस्वाते सुक्रतुजेति सुक्रतूया विवस्वातयति विवस्वाते अरे एतेताम् रोदासि रोदासि होतृवोर्ये रोदासि इति रोदासि होतृवोर्ये सघ्नोः होतृवोर्यजति होतृवोर्ये असघ्नोर्भारम् भारमयहजः अजहजो महः महो वहसो वसो इति वसो त्वमग्ने अग्ने मनहवे द्यामहवाशयः अवाशयः पुरोरवासे पुरोरवासे सुकृते सुकृते सुकृतारः सुकृतजते सुकृते सुकृतारजते सुकृतारः श्वात्रेण यत् यत्पित्रोः पित्रोर्मुच्यासे मुच्यासे पर्यात्वा त्वा पूर्वम् पूर्वहमनयन् अनयन्नापहरम् आपहरम् अपारम् पुनः पुनरिति पुनः त्वमग्ने अग्ने वृषभः वृषभः पुष्टिवर्धानः पुष्टिवर्धान उद्यहतसृचे पुष्टिवर्धानयति पुष्टिवर्धानः उद्यहतसृचे भवसि उद्यातसृजयत्युद्यहतसृजे भवसि श्रवाय्याः श्रवाययति श्रवाय्याः य आहूतिम् आहूतिमित्याहूतिम् परिवेद वेदावषत्कृतिम् वषत्कृतिमेका आयुः वषत्कृतिमिति वषाट्कृतिम् एका आयुरग्रे एका आयुरित्येक आयुः अग्रे विशाः विशा आविवाससि आविवाससीत्याविवाससि त्वमग्ने अग्ने वृजनवर्तनिम् वृजनवर्तनिम् नरम् वृजनवर्तनमिति वृजनवर्तनिम् नरम् सक्मन् विपर्षि विपर्षि विदथे विदथे विदर्शने विदर्शनयतिः विदर्शने यः शूरः साता परिहितज्ञे शूरः सातेति शूरः साता परिहितज्ञे धने परिहितज्ञ इति परिहितज्ञे धने दभ्रेभिश्चित् चित्समृहता समृहता हंसि समृतेति सामृहता हंसि भूयासः भूयास इति भूयासः त्वन्तम् त्वमग्ने अग्ने अमृतत्वे अमृतत्व उत्तमे अमृतत्वयत्यामृतत्वे उत्तमे मर्तम् उत्तममित्युत्तमे मर्तम् दधासि दधासि श्रवहते श्रवहते दिवे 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 देवयते दिवे दिवे यस्ता आदृशानः तादृशान उभया आय तदृशानजति तदृशानः उभया आय जन्महने जन्माने मयाः मयः कृणोषि प्रजाः प्रज आच स्वसूरजे सूरज इति सूरजे त्वन्नाः नो
अग्ने सनजे धना यशसं कारुं कृणिः स्तवान यदि स्तवानः कर्मापसा नवेन देवैः देवेद्यावा पृथिवी द्यावा पृथिवी इति द्यावा पृथिवी प्रावातम् अपतन्नः न जितिहिनः त्वन्नो अग्ने पित्रोरुपस्थे उपस्थ आदेवः उपस्थयित्युपस्थे आदेवः देवो देवेष्वनवद्य जाग्रभिरिति जाग्रभिः तनोकृदिति तनोकृत् बोधि प्रवहतिश्च प्रवहतिरिति प्रवहतिः च कारवे त्वम् कल्याणवसु विश्वमोपीशे ओपिश इत्योपिशे अग्ने प्रमातिस्त्वम् प्रमातिरिति प्रमातिः त्वम् पितासि असि नः नस्त्वम् त्वम् वजःकृतिति वजःकृत् तव जामजो भजमिति भजम् सन्त्वा राजाः शतिनः सहस्रिणः सुवीरैः यन्ति सुवीरपिते सुवीरम् यन्ति व्रतपा व्रतपामिति हताभ्येत्यहताभ्य त्वामग्ने प्रथममायुमायवे देवाः अकृण्वन्नहोषस्य विष्पतिमिति विष्पतिम् मनोषस्य शासानीम् पितुर्यत्पुत्रो ममहकस्य जायात इति जायहते त्वन्नो अग्ने तव देवपायुभिर्मघोनाः पायुभिरिति पायुभिः मघोनो रक्षतन्वाः तन्वश्च वन्द्येति हि वन्द्या त्राता तोकस्य तनाये गवामसि अस्य अनिहिमेषम् रक्षामानः अनिहिमेषमित्यनिमेषम् रक्षामानस्तव तव व्रत इति व्रते त्वमग्ने यज्यावे पायुरन्तारः अन्तारो निषङ्गाय चतुरक्ष इध्यसे चतुरक्षयति चतुः अक्षः इध्यस इति इध्यसे यो रातः ऊयो वृकाय रातः ऊय इति रातः ऊयः अवृकाय धायासे कीरेश्चित् चिन्मन्त्रम् मनसा वनोषितम् तमिदितम् त्वमग्ने अग्न उरुशंसाय बाघते उरुशंसायेत्योरुशंसाय बाघते स्पार्हम् यद्रेक्नः परमम् वनोषि तदिति तत् आध्यस्याचित् चित्प्रभातिरुच्यसे प्रभातिरिति प्रभातिः उच्यसे पिता पाकम् शास्सि प्रतिशाः दिशो विदुस्तारयति विदुःतहरः त्वमग्ने प्रजहत दक्षिणम् नरम् प्रजहत दक्षिणमिति प्रजहत दक्षिणम् नरम् वर्मे एव स्यूतम् वर्मेवेति वर्म इव स्यूतम् परिः पासि विश्वताः विश्वत इति विश्वताः स्वादुक्षद्मेति स्वादुक्षद्मा यो वसतौ स्योः स्योनकृतिति स्योनकृत् जीवजाजम् यजहते जीवजाजमिति जीवजाजम् यजाते सः
सोपमा उपमा दिवः उपमेत्युपमा दिव इति दिवः इमामग्ने अग्ने शरणिम् मीमृषः मीमृषो नः न इममध्वानम् अध्वानय्यम् यमगाहम दूरात् दूरादिति दूरात् आपिः पिता प्रभातिः सोम्यानाम् प्रभातिरिति प्रभातिः सोम्यानाम् भ्रुमिः रसि अस्य ऋषिकृन्मर्त्यानाम् ऋषिकृदित्येषकृत् मर्त्यानामिति मर्त्यानाम् मनुष्वदग्ने अग्ने अङ्गिरस्वदङ्गिरः अङ्गिरो यजातिवत् सदहने यजातिवदिति यजातिवत् सदाने पूर्ववच्छूते पूर्ववदिति पूर्ववत् श्रुत इति श्रुते अच्छायाहि याह्यावाह आवाह महादैव्यम् दैव्यञ्जनम् जनमासादज आसादज सादय बर्हिषि यक्षि च प्रियमिति प्रियम् एतेनाग्ने ब्रह्माना वावृधस्व शक्तिः ववृधस्वेति ववृधस्व शक्ति वा वायते यत्ते ते चक्रमा पिता वा वेतिः वा भूतप्रणेषि नेष्यभिवस्याः वस्यो अस्मान् सन्नाः न सृज सुमत्या वाजहवत्या सुमत्येति सुमत्या वादावत्येति वादवत्या इन्द्रस्य नो वीर्याणि प्रवोचम् यानि चकार प्रथमानि वज्रीति वज्रे अहिमनो अन्वपः अवस्तः प्रवक्षणाः वक्षणा पर्वतानामिति पर्वतानाम् अहिम् पर्वते शिश्रुजानम् अस्मै वज्रम् स्वर्यम् ततक्षेति ततक्ष वाश्रा इव धेनवाः वाश्राजिवेति वाश्राः इव धेनवः स्यन्दामाना अञ्जः समुद्रमव अवः जग्मुरापाः आपजत्यापाः वृषायमानो वृणीत वृषयमानजति वृषयमानः अवृणीत सोमम् त्रिकद्रुकेष्वपिबत् त्रिकद्रुकेष्विति त्रिकद्रुकेषु अपिबत् सुतस्येति सुतस्य सायकम् मघवाः दत्त मघवेति मघवाः वज्रमहन्नेनम् प्रथमदामिति प्रथमदाम् अहीनामित्यहीनाम् अहन् प्रथमदामहीनाम् प्रथमदामिति अहीनामात् माजनाममीनाः अमीनाः प्रोत उत मायाः माया इति मायाः आत्सूर्यम् जनजन्द्यामुषासम् तादीत्ना उषसमित्युषसम् तादीत्ना शत्रुम् न किल विवित्से वित्स इति विवित्से अहन् वृत्रतरम् वृत्रतरमिति वृत्रतरम् व्यंसमिन्द्राः व्यंसमिति अंसम् इन्द्रो वज्रेण महता वधेनेति वधेन स्कन्धांसि वकुलीशेन स्कन्धांसि वेति स्कन्धांसि इव कुलीशेना विवृग्ना विवृग्नेति विवृग्ना अहिष्यजते शजत उपवृक् पृथिव्याः उपवृगित्योपवृक् पृथिव्या इति पृथिव्याः अयोध्येव दुर्मदाः
अयोध्येवेत्ययोध्या इव दुर्मद आहि दुर्मदजति दुःमदाः आहि हि जुह्वे जुह्वे महावीरम् महावीरम् तु विबाधम् महावीरमिति महावीरम् तु विबाधमृजीशम् तु विबाधमिति तु विबाधम् ऋजीशमित्रेजीशम् नातारीर अतारीरस्य अस्य तबृहतिम् समृतिम् वधानाम् समृतिमिति साम्प्रतिम् वधानाम् संरुजानाः रुजानाः पिपिषे पिपिष इन्द्राशत्रुः इन्द्राशत्रुरितीन्द्रशत्रुः अपादहस्तः अहस्तो अपृतन्यत् अपतन्यदिन्द्रम् इन्द्रपास्य आस्य अस्य वज्रम् वज्रमधि अधिसानौ सानौ जघान जघानेति जघान कृष्णो बध्रीः बध्रिः प्रतिबाणम् प्रतिबाणम् बुभूषन् प्रतिबाणमिति प्रतिबाणम् बुभूषन् पुरुत्रा पुरुत्रा वृत्रः पुरुत्रेति पुरुत्रा वृत्रो अशजत् अशजद्यस्तः व्यस्त इति विअस्तः न तन्न न भिन्नम् भिन्नमामुजा अमुजा शजानम् शजानम् मनाः मनोरुह आनाः रुह आना अधीयन्ति यन्त्यापाः आपयत्यापाः याश्चित् चिद्वृत्रः वृत्रो माहिना महिना पर्यतिष्ठत् पर्यतिष्ठत्तासाम् पर्यतिष्ठदिति परि अतिष्ठत् तासामहीः अहिः पत्सुतश्रीः वत्सुतश्रीर्बभूव वत्सुतश्रीरिति वत्सुतः श्रीः बभूवेति बभूव नीचावाजा अभवत् नीचावाजा इति नीचावाजाः अभवद्वृत्रपुत्रा वृत्रपुत्रेन्द्राः वृत्रपुत्रेति वृत्रपुत्रा इन्द्रो अस्याः अस्या अववधाः वधज्जभार जभारेति जभार उत्तरासूः उत्तरेत्युदुत्तरा सूरधारः अधारः पुत्रः पुत्र आसीत् आसीद्दानोः दानुश्रजे श्रे सह वत्स सह वत्सान सह वत्सेति सह वत्स न धेनुः धेनुरिति धेनुः अरिष्ठन्ति नाम निवेशनानाम् अनिवेशनानाम् काष्ठानाम् अनिवेशनानामित्यनिवेशनानाम् काष्ठानाम् मध्ये मध्ये निहितम् शरीरम् निहितमिति निहितम् शरीरमिति शरीरम् वृत्रस्य निन्यम् विचारन्ति चरन्त्यापाः आपो दीर्घम् तमाः तम आशयत् अशयदिन्द्रः शत्रुः इन्द्रशत्रुरितीन्द्रशत्रुः दासपत्नीरहि गोपाः दासपत्नीरिति दासपत्नीः अहि गोपा अरिष्ठन् अहि गोपायित्यहि गोपाः अरिष्ठन्निरुद्धाः निरुद्धा आपाः निरुद्धा इति निरुद्धाः आपः पणिने एव गावाः पणिनेवेति पणिना इव गाव इति गावाः अपाम्बिलम् बिलमपीहितम् अपीहितम् यत् अपीहितमित्यपिहितम् यदासीत् आसीद्वृत्रम् वृत्रम् जघन्वान् जघन्वान् अपतत् तद्वावार वारेति ववार अश्व्यो वाराः वारो अभवः अभवस्तत् तदिन्द्र सृके यत् यत्त्वा प्रत्यहन् देवः प्रत्यहन्निति प्रति अहन् देव एकाः एक इत्येकाः अजायोगाः गा अजायः अजायः शूरसोमम् सोममव अव आसृजः असृजः सर्तहवे सप्त सिन्धूनिति सिन्धून् नास्मै विद्युदिति विद्युत् न तन्यतुः सिषेधेति सिषेध न याम्यहमकीरद्भ्रातुनिम् चेति च इन्द्रश्च च यद्यो युधाते अहिः युजुधाते इति युजुधाते
अहिश्च चोत उतापरेभ्यः अपरेभ्यो मघवा मघवापि मघवेति मघवा विजिज्ञे जिज्ञ इति जिज्ञे अहेर्यातारम् यातारङ्कम् कमः पश्यः अपश्य इन्द्रहृदि हृदि यत्ते ते जग्नुषाः जग्नुषोभिः भीरगच्छत् अगच्छदित्यगच्छत् नवः च यत् यन्नपतिम् नपतिम् च स्रवन्तेः स्रवन्ते श्येनः श्येनो न भीतः भीतो अतारः अतारो रदांसि रदांसीति रदांसि इन्द्रो यातः यातो वहसितस्य अवहसितस्य राजा अवासितस्येत्यवसितस्य राजा शमस्य शमस्य च शृङ्गिणाः शृङ्गिणो वज्राबाहुः वज्राबाहुरिति वज्रबाहुः स्वेत् इदु राजा ॐगित्यो राजा क्षयते क्षयति चर्षणीनामरान् अरान् न नेमिः परिता ता बभूव बभूवेति बभूव हरिः ॐ इति प्रथमाष्टके द्वितीयोऽध्यायः। ஸ்ரீகுருப்யோ நமஹ. ஸ்ரீ ஆச்சாரியர்களுடைய பரிபூர்ண அனுகிரகத்தோடு இந்த ஆஸ்திக தர்மம் என்றுதான் இந்த ஸ்தாபனமானது ஆஸ்திக மகாஜனங்கள் அனைவருக்கும் பலவிதமான சத்காரியங்களில் ஈடுபடும்படியாக பிரேரணை பண்ணி வருது. அந்த ரீதியில் முக்கியமாக நமக்கு சந்தியாவந்தனமானது ரொம்ப முக்கியமானது. ஸ்ரீ ஆச்சாரியருடைய உத்தரவின் பேரில் திராவிட சம்பிரதாயம் தமிழ் சமஸ்கிருதம் மலையாள மொழிகளிலும், ஆந்திர சம்பிரதாயம் தமிழ் சமஸ்கிருதம் தெலுங்கு லிபிகளிலும் இந்த புஸ்தகமானது வெளியிடப்பட்டுள்ளது. மேலும் இந்த கர்மாக்களை செய்வதற்கு பஞ்சாங்கம் மிகவும் முக்கியமானது. அந்த பஞ்சாங்கமானது வாக்கிய முறைகளிலும் திருக்கணித முறைகளிலும் கணிக்கப்பட்டு பாரம்பரியமாக வருகிறது. அது நாம் இருக்கும் இடத்தின் சூரிய உதயத்தை மையமாக கொண்டோ அல்லது சமீபத்திய இடத்தின் சூரிய உதயத்தை மையமாக கொண்டோ கணிக்கப்பட்டு இருந்தால்தான் சரியான ஒரு அது கணிதமானது பூர்ணமாக இருக்கும் என்பதனால் நமது ஆஸ்திக தர்மம் பப்ளிகேஷன் மூலமாக இந்தியாவின் முக்கிய நகரங்களான சென்னை, மும்பை, டெல்லி, கல்கத்தா, பெங்களூர், ஹைதராபாத் மற்றும் கோயம்புத்தூர், மதுரை, தஞ்சாவூர் போன்ற நகரங்களுக்கும் சேர்த்தும் 9 இடங்களுக்காக இந்த பஞ்சாங்கம் அளிக்கப்பட்டு கடைகளிலும் ஸ்தாபனங்களிலும் மட்டங்களிலும் மேலும் நேரடியாகவும் விற்பனை செய்து வருகிறோம். அனைவரும் அதனை பெற்று கர்மாக்களை சரிவர செய்யுமாறு கேட்டுக்கொள்கிறோம். அனைவரும் ஆஸ்திக தர்மம் .org என்னும் இணையதளத்தின் மூலமாக நாம் அதில் இருக்கக்கூடியதான விஷயங்களை பெற்றுக்கொண்டு மேலும் சந்தேகங்கள் இதற்கு 9940100056 என்ற நம்பருக்கு வாய்ஸ் மெசேஜ் செய்து வாட்ஸ்அப் மூலமாக வாய்ஸ் மெசேஜ் செய்து தங்களுடைய சந்தேகங்களை போக்கிக் கொண்டு இந்த இணையதளத்தின் மூலமாக வெளியிடப்பட்டுள்ள ஆவணிவட்ட சங்கல்பம், தர்ப்பண சங்கல்பங்கள், விரத பூஜா சங்கல்பங்களையும் பெற்று அனைவரும் கர்மாக்களை செய்வோம், பலனை அடைவோம், பிறவி பயனை அடைவோமாக. ஹரஹர சங்கர, ஜெய் ஜெய் சங்கரா.